पुत्राणाम् आचार्यं महतीञ्चमु योऽयं द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुनि युयुधानो विराटश्च द्रुपदश्च महारथाः दृष्टकेतुश्चेतिताम्नः काशीराजश्च वीर्यवान् पुरजित्कुन्तिभोजश्च शैवश्च नरपुङ्गवा आमनुष्यश्च विकान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च शरये महाभारताः अस्माकं तु विशिष्टाये तद्दिवोजनिजोत्तमा मायकामनसैन्यस्य शम्यातं ताम्रमीलिते भवानि भीष्मश्च कर्णश्च कृपाश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौभद्रस्तथैव अन्ये च बहवः शूलामदत्ते त्यक्तजीविताः नानाशस्त्रपरायणाः सर्वे युद्धविशारदाः पर्याप्तं तदस्माकं बलं भीष्माभिलक्षितं पर्याप्तं त्वमेतेषां बलं भीष्माभिलक्षितम्. ಧನ್ಯವಾದಗಳು.